क्षं च मे मयश्च मे प्रियं च मे सुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वसश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमं च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे शीलं च मे लयश्च मृतं च मे मृतं च मे यक्ष्मं च मे नामायश्च मे जीवातुश्च मे दीर्घायुत्वं च मे समित्रं च मे भयं च मे सुगं च मे शयनं च मे सुषा च मे सुदिनं च मे ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः।